सभी स्टूडेंट्स को मेरा नमस्कार। मैं तनुजा, फाइनल ईयर बीएमए स्टूडेंट हूँ। हम आज अष्टांग हृदय सूत्र स्थान का पहला अध्याय आयुष्कामी अध्याय का पठन करने जा रहे हैं। अगर आप भी इसी तरह हर रोज लय में पठन करें तो आपको भी यह अध्याय जल्दी से याद हो जाएगा। अष्टांग हृदये सूत्र स्थानम प्रथमोऽध्यायः। रागादिरोगान् सततानुषक्तान् अशेषकाय प्रसृतान् शेषान् औत्सुक्यमोहारतिदाञ्जघान यो पूर्ववैद्याय नमोऽस्तु तस्मै। अथात आयुष्कामीयमध्यायं व्याख्यास्यामः इति हस्माहुरात्रेयादयो महर्षयः। आयुक्कामयमानेन धर्मार्थसुखसाधनम् आयुर्वेदोपदेशेषु विधेयः परमादरः। ब्रह्मा स्मृत्वायुषो वेदं प्रजापतिमजिग्रहत् सोऽश्विनौ तौ सहस्राक्षं सोत्रिपुत्रादिकान् मुनीन् तेऽग्निवेशादिकांस्ते तु पृथक् तन्त्राणि ते निरे तेभ्योऽतिविप्रकीर्णेभ्यः प्रायः सारतरोच्चयः क्रियतेष्टाङ्गहृदयं नातिसंक्षेपविस्तरम् कायबालगृहोर्ध्वाङ्ग शल्यदंष्ट्राजरावृषान् अष्टावङ्गानि तस्याहुश्चिकित्सायेषु संश्रिता वायुः कफश्चेति त्रयो दोषा समासतः विकृता विकृता देहं घ्नन्ति ते वर्तयन्ति च ते व्यापिनोऽपि वृन्नाभ्यो रदो मध्योर्ध्वसंश्रयाः वयोः रात्रिभुक्तानां तेऽन्तमद्यादिकाक्रमात् तैर्भवेत् विषमस्तीक्ष्णो मन्दश्चाग्निः समैः समः कोष्ठक्रूरो मृदुर्मध्यो मध्यः स्यात्तैः समैरपि शुक्रार्तवस्थैर्जन्मादौ विषेणेव विषक्रिमेः तैश्च तिस्रः प्रकृतयो हीनमध्योत्तमाः पृथक् समधातुः समस्तासु श्रेष्ठा निन्द्या द्विदोषजाः तत्र रुक्षो लघुः शीतः खरः सूक्ष्मश्चलोनिलः पित्तसस्नेहतीक्ष्णोष्णं लघुविस्रं सरन्द्रवम् स्निग्धशीतो गुरुर्मन्दः श्लक्ष्णो मृत्स्नस्थिरः कफः संसर्गसन्निपातश्च तद्वितृक्षयकोपतः रसासृङ्मांसमेधोऽस्थि मज्जशुक्राणि धातवः सप्तदुःश्यामलामुत्र शकृत्स्वेदादयोऽपि च वृद्धिसमानैः सर्वेषां विपरीतैर्विपर्ययः रसास्वाद्वं ललवण तिक्तोषणकषायकाः षड्द्रव्यमाश्रितास्ते च यथा पूर्वं बलावहाः तत्राद्यामारुतं घ्नन्ति त्रयस्तिक्तादयः कफं कषायतिक्तमधुरा पित्तमन्ये तु कुर्वते शमनं कोपनं स्वस्थ हितं द्रव्यमिति त्रिधा उष्णशीतगुणोत्कर्षात् तत्र वीर्यं द्विधा स्मृतं त्रिधा विपाको द्रव्यस्य स्वाद्वं लकटुकात्मकः गुरुमन्दहिमस्निग्ध श्लक्ष्णसान्द्रमृदुस्थिरः गुणाः सूक्ष्मविशदा विंशतिः स विपर्ययः कालार्थकर्मणां योगो हीनमिथ्यातिमात्रकः सम्यग् योगश्च विज्ञेयो रोगारोग्यैककारणम् रोगस्तु दोषवैषम्यं दोषसाम्यमरोगता निजागन्तु विभागेन तत्र रोगाद्विधा स्मृताः तेषां कायमनोभेदात् तदिष्ठानमपि द्विधा रजस्तमश्च मनसो द्वौ च दोषावुदाहृतौ दर्शनस्पर्शनप्रश्नैः परीक्षेत च रोगिणं रोगान्निदानप्राग्रूपलक्षणोपशयाप्तिभिः भूमिदेहप्रभेदेन देशमाहुरिह द्विधा जाङ्गलं वातभूयिष्ठमानुपं तु कफोल्बणम् साधारणं सममलं त्रिधा भूदेशमादिशेत्
क्षणादिव्याध्यवस्था च कालो भेषजयोगकृत् शोधनं शमनं चेति समासादौषधं द्विधा शरीरजानां दोषाणां क्रमेण परमौषधम् बस्तिर्विरेको वमनं तथा तैलं घृतं मधु धीधर्यात्मादिविज्ञानं मनोदोषौषधं परम् विषग्द्रव्याण्युपस्थाता रोगी पादचतुष्टयं चिकित्सितस्य निर्दिष्टं प्रत्येकं तच्चतुर्गुणम् दक्षसिद्धार्थशास्त्रार्थो दृष्टकर्मा शुचिर्भिषक् बहुकल्पं बहुगुणं सम्पन्नं योग्यमौषधम् अनुरक्तशुचिर्दक्षो बुद्धिमान् परिचारकः आढ्यो रोगी भिषग्वश्यो ज्ञापकः सत्त्ववानपि साध्यो साध्य इति व्याधि द्विधातौ तु पुनर्द्विधा सुसाध्यकृच्छ्रसाध्यश्च याप्यो यश्चानुपक्रमः सर्वौषधक्षमे देहे यूनः पुंसो जितात्मनः अमर्मगोल्पहित्वग्र रूपरूपोऽनुपद्रवः अतुल्यदुष्यदेशर्तु प्रकृतिः पादसम्पदि ग्रहेष्वनुगुणेष्वेक दोषमार्गो नवः सुख शस्त्रादिसाधनकृच्छ्र सङ्करे च ततो गतः शेषत्वादायुषो याप्य पथ्याभ्यासाद्विपर्यये अनुपक्रम एव स्यात् स्थितोऽत्यन्तविपर्यये औत्सुक्यमोहारतिकृत् दृष्टरिष्टोक्षनाशनः त्यजेतार्थं भिषग्भूपैर्द्विष्टं द्विषं हीनोपकरणं व्यग्रमविधेयं गतायुषम् चण्डं शोकातुरं भीरुं कृतघ्नं वैद्यमानिनं तन्त्रस्यास्य परञ्चातो वक्ष्यते ध्यायसङ्ग्रहः आयुष्कामधिनर्द्विहा रोगानुत्पादनद्रवाः अन्नज्ञानान्नसंरक्षा मात्राद्रव्यरसाश्रयाः दोषादिज्ञानतद्भेद तच्चिकित्साद्युपक्रमाः शुद्ध्यादिस्नेहनस्वेद रेखास्थापननावनम् धूमगण्डूषदृक्सेक तृप्तियन्त्रकशस्त्रकं शिराविधि शल्यविधि शस्त्रक्षाराग्निकर्मिकौ सूत्रस्थानविमेध्याया शारीरमुच्यते गर्भावक्रान्ति तद्व्यापदङ्गमर्मविभागिकम् विकृतिर्दूतजं षष्ठं निदानं सार्वरोगिकं ज्वरासृक्श्वासयक्ष्मादि मदात्यर्शोऽतिसारिणं मूत्राघातप्रमेहाणां विध्रत्याद्युदरस्य च पाण्डुकुष्ठानिलार्तानां वातास्रस्य च षोडश चिकित्सितं ज्वरे रक्ते कासे श्वासे च यक्ष्मणि वमौ मदातयर्षत्सु विषे द्वौ च मूत्रिते विध्रदौ गुल्मजठर पाण्डुशोफ विसर्पिषो कुष्ठश्वित्रानिलव्याधि वातास्रेषु चिकित्सितं द्वाविंशतिरिमेध्याया कल्पसिद्धिरतः परं कल्पो वमेर्विरेकस्य तत्सिद्धिर्बस्ति कल्पना सिद्धिर्बस्त्यापदां षष्ठो द्रव्यकल्प अत उत्तरं बालोपचारे तद्व्याधौ तद्ग्रहे द्वौ च भूतगे उन्मादेऽर्थश्रुतिभ्रंशे द्वौ वर्त्मसु सन्धिषु दृक्तमो लिङ्गनाशेषु त्रयो द्वौ च सर्वगे कर्णनासामुखशिरो व्रणे भङ्गे भगन्दरे ग्रन्थ्यादौ क्षुद्ररोगेषु गुह्यरोगे पृथग्द्वयम् विषे भुजङ्गे कीटेषु मूषकेषु रसायने चत्वारिंशोऽनपत्यानां मध्यायो बीजपोषणः इत्यध्यायशतं विंशं षड्भिस्थानैरुदीरितम् इति श्रीवैद्यपति सिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने आयुष्काम्यो नाम प्रथमोऽध्यायः समाप्तः। धन्यवाद।